सुप्रभातम्। मम नाम गौहरः अस्ति। अहम् अष्टम कक्षायां पठामि। किम् अस्ति कोरोना विषाणुः? किम् अस्ति कोरोना विषाणुः? एकः विश्वव्यापी संक्रमणम् अस्ति। अस्य विषाणुः उत्पत्ति चीन देशस्य वुहान नगरात् अभवत्। कोरोना नामक संक्रमणस्य प्रकोपः अति भयावह अस्ति। विश्वस्य समस्त राष्ट्रः कोरोना नामक संक्रमण प्रभावितः सन्ति। अस्माकं भारत देशः अपि कोरोना संक्रमण प्रभावितः अस्ति। कोरोना विषाणुः अनेक प्रकाराणां रोगः एकः समूह अस्ति। यथा तीव्र ज्वरं भवति, श्वास नलिकासु संक्रमण, श्वास रोगः भवन्ति, यथा श्वासः अवरुद्धः भवन्ति, शनैः शनैः चलति च, कंठे पीड़ा अपि भवति, प्राणवायु स्तरं निम्नः भवति। अस्य रोगस्य अत्यंत प्रभावेन मनुष्यस्य मृत्युः अपि भवति। कोरोना संक्रमण सुरक्षार्थं निम्ना उपाया करणीया। कोरोना महामारी काले गृहे वास उत्तम भवति। जनानां समूहे न गन्तव्यम्। यदि गन्तव्यं चेत् द्वि गजस्य सामाजिक अंतरम् आवश्यकम्। सर्वदा मुख संरक्षणम् अवश्य धारणीयम्। समय समय हस्त प्रक्षालनम् आवश्यकम्। सैनिटाइजर इत्यस्य प्रयोगः अति आवश्यकम् वर्तते। समय समय उष्णं जलं पिबेत्। रात्रिकाले हरिद्रा सम्मिश्रितं दुग्धं अवश्यं पानीयम्। रोग प्रतिरोधक क्षमता संवर्धनाय पौष्टिकम् आहारम् अवश्यं खादनीयम्। वर्तमान काले कोरोना संक्रमणस्य रोग द्रव्य निवेशनम् सर्वदा उपलब्धम् अस्ति। कोरोना विषाणुः अवरोधार्थं सर्वेषां जनानां सहयोगम् अति आवश्यकम् वर्तते। रोगात् सुरक्षा एव अति उत्तम उपायः अस्ति। कोरोना दद्यति संकटं, रक्षतु सर्वजीवनं। धन्यवादः।